नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्रतः अन्तिमः श्लोकः त्रयश्चत्वारिंशत्तमः श्लोकः अहमत्र पठामि। एवं बुद्धे परं बुद्ध्वा संस्थभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। अतः श्लोकस्य पदच्छेदः एवं बुद्धेः परं बुद्ध्वा संस्तभ्य आत्मानम् आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। अनन्तरं श्लोकस्य अन्वयः हे महाबाहो एवं बुद्धेः परम् आत्मानं बुद्ध्वा आत्मना आत्मानं संस्तभ्य दुरासदं कामरूपं शत्रुं जहि। अन्ते श्लोकस्य सारांशश्च भो वीर अर्जुन इत्थं बुद्धेः परं श्रेष्ठं भवति आत्मानमिति परमं सत्यं ज्ञात्वा मनः निश्चयात्मिकया बुद्ध्या नियन्त्र्य कामरूपिणं शत्रुं त्वं हन्य। धन्यवादः।